ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैरुण्यैर्महर्षिभिर्हृदिमन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तरां नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः फिट्सूत्रप्रकरणस्य स्वरप्रकरणेपि फिट्सूत्रप्रकरणं पठ्यमानमस्ति। फिट्सूत्रप्रकरणस्य पञ्चमः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः। तत्र सर्वादौ अस्माभिः सूत्रं पठितं पान्तानां गुरुवादीनां नाम गुरुवादयः शब्दाः परन्तु पान्ताः वर्तन्ते तेषां। तत्र द्वितीयस्य अचः उदात्तः भवति पादपः आतपः लघ्वादीनां तु अनूपं द्व्यचां तु नीपम् इति प्रत्युदाहरणपूर्वकं विचारः कृतः। ततः सूत्रं पठितं युतान्यण्यन्तानाम् इति। नाम तत्र त्र्यचकानि प्रातिपदिकानि येषामन्ते युत अनि अणि एतेषु कोऽपि यदि भवति तर्हि तस्य द्वितीयस्य अचः उदात्तः भवति इति। तर्हि अयुतं धमनिः विपणिः इति उदाहरणानि क्रमशः पठितानि। ततः सूत्रं पठितं मकरवरूढः पारेवत वितस्तेक्ष्वार्जिद्राक्षा कलोमा काष्ठापेष्ठा काशीनामादिर्वा इति। मकरादयः ये वर्तन्ते तेषां द्वितीयः विकल्पेन उदात्तः भवति इति सूत्रस्य अर्थः दृष्टः। सूत्रोक्तशब्दाः एव उदाहरणत्वेन च अत्र भवन्ति इति च स्पष्टता प्राप्ता। ततः छन्दसि च इति सूत्रं पठितम् अमकराद्यर्थः आरम्भः इत्युक्तं लक्ष्यानुसारात् आदिर्द्वितीयं च उदात्तं ज्ञेयं क्व छन्दसि शब्दानाम् इति भावः। मकरवरूढ इत्यादिभ्यः भिन्नाः सन्ति ये तेषां। ततः कर्मादीनां च क्षन्तव्यः कर्दमादीनां च इति अग्रिमं सूत्रं पठितं। तत्र कर्दमादिगणपठितानां शब्दानाम् आदिः द्वितीयश्च अच् विकल्पेन तत्र उदात्ततां भजते। कर्दम इत्यादीनि तत्र उदाहरणानि भवन्ति। ततः सुगन्धिते जनस्य ते वा इति सूत्रं पठितम् आदिर्द्वितीयं ते शब्दश्चेति त्रयः पर्यायेण उदात्ताः भवन्ति। क्व सुगन्धिततेजन इति शब्दे सम्यक् सुगन्धिततेजनाः इति उदाहरणं तत्र दृष्टं। ततः नपः फलान्तानाम् इति अग्रिमं सूत्रं पठितम् आदिर्द्वितीयं वा उदात्तं भवति इति अर्थः पठितः। राजादनफलम् इति उदाहरणम् अत्र दृष्टं। ततः यान्तस्यान्त्या पूर्वम् इति सूत्रमग्रिमं पठितं। शब्दः अन्ते भवति यस्य प्रातिपदिकस्य तादृशस्य प्रातिपदिकस्य अन्त्यात् पूर्वः यः च सः उदात्तः भवति कुलायः इति उदाहरणं तत्र साधितं। ततः थान्तस्य च नालघुनी इति अग्रिमं सूत्रं पठितं। नाशब्दः लघु च उदात्ते स्तः कस्य थान्तस्य शब्दस्य सनाथा सभा इति उदाहरणं दृष्टं। ततः अग्रिमं सूत्रं पठितं शिशुमारोदुम्बरबलिवर्दोष्ट्रारपुरूरवसाञ्च इति। अन्त्यात् पूर्वम् उदात्तं द्वितीयं वा येषां शब्दानां केषां शिशुमार इत्यादीनां शब्दानां तत्र इमानि एव उदाहरणानि भवन्ति ये शब्दाः प्रकृते यानि शब्दस्वरूपाणि सूत्रे पठितानि तानि। ततः सूत्रं पठितं साङ्काश्य काम्पिल्यनासिक्यदार्वाघाटानाम् येषां शब्दानां द्वितीयम् उदात्तं विकल्पेन भवति इति अर्थः दृष्टः। इमान्येव च उदाहरणानि तत्र भवन्ति। ततः ईशान्तस्य हयादेरादिर्वा इति सूत्रं पठितम्। ईशान्तः शब्दः भवेत् हलादिः भवेत् तस्य आदिः विकल्पेन उदात्ततां भजते हलीशा लाङ्गलीशा इति उदाहरणद्वयं दृष्टं। ततः सूत्रं पठितम् उशीरदाशेर कपालपलाल शैवाल श्यामाकशारीर शराव हृदय हिरण्यारण्यापत्यदेवराणाम् इति तत्र उक्तम् येषाम् आदिरुदात्तः स्यात् नाम उशीर् इत्यादि शब्दानाम् आदिरुदात्तो भवति इति। ततः महिष्यषाढयोर्जायेष्टकाख्या चेत् इति अग्रिमं सूत्रं पठितं। तत्र महिषी अषाढः इत्यनयोः यथासङ्ख्यं जाया इष्टका इति च आख्या यदि भवति तर्हि तत्र आदिरुदात्तता भवति। ततः महिषी जाया आषाढः उपदधाति इति उदाहरणं तत्र अस्माभिः दृष्टं। ततः इति फिट्सूत्रेषु तृतीयः पादः इति
तत्र अस्माभिः तृतीयस्य पादस्य उपसंहृतिः कृता, ततः च पिटसूत्रेषु चतुर्थस्य पादस्यापि आरम्भः कृतः। तत्र प्रथमं सूत्रं पठितं शकटिशकट्योरक्षरमक्षरं पर्यायेण इति। तत्र नाम शकटि ह्रस्वान्तः, शकटी दीर्घान्तः च इत्यनयोः प्रातिपदिकयोः प्रत्येकम् अच् पर्यायेण उदात्तः भवति इति। शकटिः शकटी इति एतदेव उदाहरणमत्र स्वरभेदेन दृष्टम्। ततश्च गोष्ठजस्य ब्राह्मणनामधेयस्य इति अग्रिमं सूत्रं पठितम्। अक्षरमक्षरं पर्यायेण उदात्तं भवति। कस्य? गोष्ठज इति शब्दस्य। गोष्ठजः ब्राह्मणः इति उदाहरणं दृष्टम्। अन्यत्र तु गोष्ठजः पशुः, तत्र उक्तं कृदुत्तरपदप्रकृतिस्वरेण अन्तोदात्तः अयं भवति इति च तत्र पठितं। ततः अग्रे अस्माभिः सूत्रं पठितं पारावतस्योपोत्तमवर्जं। नाम पारावतशब्दस्य उपोत्तमवर्जं यः अच् भवति सः उदात्ततां भजते। शेषं क्रमेण उदात्तं नाम उपोत्तमम् एकं वर्जयित्वा इति भावः। पारावतः इत्येव तत्र उदाहरणं भवति इति दृष्टं। ततः धूम्रजानुमुञ्जकेशकालवालस्थालिपाकानाम् अधूजलस्थानाम् इति सूत्रं पठितम्। अस्य अर्थः दृष्टः। येषां चतुर्णां धूप्रभृतींश्चतुरो वर्जयित्वा शिष्टानि क्रमेण उदात्तानि भवन्ति इति सूत्रस्य अर्थः पठितः। धूम्रजानुः, मुञ्जकेशः, कालवालः, स्थालिपाकः इत्यादीनि उदाहरणानि उदात्तस्वरभेदेन दृष्टानि। ततश्च कपिकेश हरिकेशयोश्छन्दसि इति सूत्रं पठितम्। अनयोः द्वयोः शब्दयोः प्रत्येकम् अच् पर्यायेण उदात्तः भवति इति अर्थः दृष्टः। कपिकेशः हरिकेशः इति एतदेव अत्र उदाहरणद्वयं भवति। ततः ञङ् स्वरौ स्वरितौ इति, नाम ञङ् अपि च स्वर् इति इत्यनयोः शब्दयोः यः अच् भवति सः स्वरितः भवति इत्येतस्य अर्थः दृष्टः। तदनन्तरं न्यर्बुदव्यल्कषयोरादिः इति सूत्रं पठितम्। अनयोः द्वयोः शब्दयोः आदिः स्वरितः भवति इति तत्र अर्थः दृष्टः। उदाहरणं तु एतदेव भवति, स्वरे विशेषः दृष्टः। ततश्च तिल्यशिक्यकाश्मर्यधान्यकन्याराजन्यमनुष्याणामन्तः स्वरितः स्यात्। नाम एतेषां तिल्यादीनां शब्दानां तत्र अन्तः स्वरितः भवति इति सूत्रस्य अर्थः दृष्टः। तिल्यानां भवनं क्षेत्रं तिल्यं यतो नामः इति प्राप्ते अत्र अन्तोदात्तता नैव प्रकृते अन्तस्य स्वरितत्वविधानं प्रकृते विधीयते। एवमेव अन्यत्रापि अन्येषु शब्देषु अपि अन्ते विद्यमानस्य स्वरस्य स्वरितविधानं प्रकृतसूत्रेण अस्माभिः दृष्टम्। ततः गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थम् आसन् इति चेत् यद्यपि गतपाठे अस्माभिः या कापि तत्र व्याख्यापङ्क्तिरेव न पठिता, नैव व्याख्यापङ्क्तयः पठिता सत्यं। तत्र नाम उशीर, अत्र श्यामाकग्रहणं चिन्त्यं धान्यानां च वृद्धक्षान्तानाम् इत्यनेनैव सिद्धत्वात्। ततः उक्तम् इदमेव ज्ञापयितुं मूले धान्यानाम् इत्यत्र श्यामाक इत्युदाहृतं देवरग्रहणमपि चिन्त्यं लघावन्त इत्यनेनैव सिद्धत्वात्। हृदयग्रहणं स्वाङ्गानामकुर्वादीनाम् इति द्वितीयस्योदात्तत्वं बाधितुम् अन्येषां लघावन्तेति प्राप्ते वचनं। महिष्य एतयोरादिरुदात्तः स्यात् यथा संख्यं जायाख्यायाम् इष्टकाख्यायां च इति तृतीयः पादः। इमाः व्याख्यापङ्क्तयः गते पाठे सम्पन्नाः। अयञ्च अस्माकं क्रमे भिष्टसूत्रप्रकरणस्य तत्र पञ्चमः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे भिष्टसूत्रप्रकरणस्यास्य षष्ठस्तत्र पाठः आरब्धः भवति। तत्र षष्ठे अस्मिन् पाठे अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। व्याख्यात्राग्रिमं सूत्रं न व्याख्यातं, वयं पश्यामः, वयं तस्य अर्थम् उदाहरणं च पश्यामः। सूत्रं भवति एवं: बिल्वभक्ष्यवीर्याणि छन्दसि इति। बिल्वभक्ष्यवीर्याणि इति
प्रथमाविभक्तेः बहुवचनान्तं भवति बिल्वादीनां शब्दानां प्रकृते तत्र इतरेतरयोगद्वन्द्वः भवति छन्दसि इति सप्तम्यन्तं भवति फिषः फिषोन्तोदात्तः इत्यतः फिषः इत्यनुवर्तते ञङ् स्वरौ स्वरितौ इत्यतः स्वरितौ इति पदं तत्र लिङ्गवचनपरिणामेन स्वरितानि इत्येवं कृत्वा अत्र अनुवर्तते। तर्हि कोऽर्थः मूले उक्तम् अन्तःस्वरितानि इत्युक्तम् एवं खलु। तर्हि गतसूत्रात् अन्तः इत्येतस्यापि अनुवर्तनमत्र भवति इति भावः। एवञ्च बिल्वादयः ये शब्दाः वर्तन्ते एतेषाम् अन्ताः स्वराः स्वरिताः भवन्ति इति अर्थः। तत्र ननो बिल्वस्य उदतिष्ठत् इत्यस्ति। अत्र तदेव अन्तस्य उदात्तत्वं ततः शेषनिघातः ततः उदात्तादनुदात्तस्य स्वरितः इति वकारात् परतः अकारः विद्यमानः सः स्वरितः भवति इति भावः। एवमेव भक्ष्यं वीर्यम् इति अपि अत्र उदाहरणद्वयं भवति। सम्यक्। ततः अग्रिमं सूत्रं भवति त्वत्व व्याख्याता इङ्गितं करोति सूत्रं प्रति त्वत्व। वयं सूत्रं पठामः त्वत्व समसिमेत्यनुच्चानि। एवं खलु। कथं विग्रहः त्वत् त सम सिम एवं खलु। एतेषाम् अत्र द्वन्द्वसमासः वर्तते त्वत्व सम सिम। एतत् पदम् अविभक्तिकं भवति। इति अव्ययम् अनुच्चानि इति प्रथमविभक्तेः एकवचनान्तं भवति। फिषोन्तः उदात्तः इत्यतः फिषः इत्यनुवर्तते अनुच्च इति तत्र अनुच्चानि इति प्रथमविभक्ते बहुवचनान्तं भवति। एतानि सर्वानुदात्तानि व्याख्याता कथयति। अनुच्चशब्दः सर्वानुदात्तार्थे अत्र फिट् सूत्रे प्रयुक्तः वर्तते। नाम त्वत् त्व सम सिम एवं खलु। एते सर्वनामसंज्ञकानि यानि प्रातिपदिकानि यानि इमानि वर्तन्ते तेषां सर्वानुदात्तता भवति। त्वत् त्व एवं खलु। त्वत् त्व त्वत् त इति न त्वत् त्व समसिम। अस्तु समीचीनं। सर्वत्रापि अत्र एकः अच् वर्तते एव। अतः अस्य सर्वस्यापि किम् अनुदात्तता भवति इति भावः। स्तरीरुत्वत् एवं खलु। स्तरीरुत्वत् एवं खलु। तर्हि प्रकृतत्वत् इति यद् वर्तते प्रातिपदिकं तस्य प्रकृतसूत्रेण अनुदात्तता भवति। सम्यक्। ततः उतत्वः पश्यन् इत्यत्र त्व इति अस्ति खलु तस्यापि अनुदात्तता भवति। ततः नभन्तामन्यके समे एवं खलु। तर्हि सम इत्यस्य शब्दस्य अपि प्रकृते उदात्तता भवति वा न वा। समेति प्रथमविभक्ते बहुवचनान्तं भवति। सर्वानुदात्तं भवति। उभयोः अपि अनुदात्तत्वं प्रकृते भवति सर्वस्यापि स्वरस्य। ततः सिमस्मै सर्वस्मै इतिवत् सिमस्मै एवं खलु। प्रकृतसूत्रेण सर्वानुदात्तता प्रकृते भवति इति भावः। अयं विशेषः अत्र वर्तते। व्याख्याता किं कथयति सिमशब्दस्य अथर्वणे वेदे उदात्तः इति कथयति। अस्तु अग्रे सूत्रं भवति निपाता आद्युदात्ताः इति। निपाताः इति प्रथमविभक्तेः बहुवचनान्तं भवति। आद्युदात्ताः इति अपि प्रथमविभक्तेः बहुवचनान्तं भवति। एवं खलु।
निपाताः के भवन्ति इति वयं जानीमः। प्राग्रीश्वरान् निपाताः इति सविस्तरम् अस्माभिः तत्र पठितं। तर्हि तत्र एकम् उदाहृतं किं स्वाहा इति। अयं निपातः वर्तते, अतः अत्र आद्युदात्तः भवति, ततः शेषनिघातत्वात् अपरस्य अनुदात्तत्वं भवति। उदात्ताद् अनुदात्तस्य स्वरितः इत्यनेन तत्र स्वरितविधानं भवति। सम्यक्। एतावत् अन्येषु निपातेषु अपि एवं द्रष्टव्यम्। ततः अग्रिमं सूत्रं भवति उपसर्गाश्चाभिवर्जम् इति। एवं खलु उपसर्गाः प्रथमाविभक्तेः बहुवचनान्तं भवति, च इति अव्ययपदं भवति, अभिवर्जम् इति प्रथमान्तं पदं भवति। निपाताः आद्युदात्ताः इत्यतः आद्युदात्ताः इत्यनुवर्तते, भिषोन्तोदात्तः इत्यतः भिषः इति च अनुवर्तते। सम्यक्। ततः अस्य अर्थः भवति, व्याख्याता कथयति पश्यन्तु। अभिशब्दं वर्जयित्वा उपसर्गाः आद्युदात्ताः स्युः, उपसर्गाः आद्युदात्ताः भवन्ति इति भावः। सम्यक्। इति नैव सम्यक् सम्यक्। तर्हि अभीत्य इति एतद् विहाय प्रसं निस निरदुस् इति ये वर्तन्ते तेषाम् आद्युदात्तत्वं भवति। सम्यक्। यत्र स्वरद्वयमस्ति उप इत्यादिषु अभि इत्यादिषु तत्र शेषनिघातः, ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितादिविधानमपि अत्र द्रष्टव्यम्। सम्यक्। एवं खलु इत्यस्ति विशेषः। अग्रे सूत्रं भवति एवादीनामन्तः इत्यस्ति। एवादीनाम् इति षष्ठीविभक्ते बहुवचनान्तं भवति, अन्तः इति प्रथमान्तं भवति। भिषोन्तोदात्तः इत्यतः भिषः उदात्तः इति अनुवर्तते। एवादिगणे पठितानां शब्दानाम् अन्तः अच् उदात्तः भवति इति मूले कथयति। एवमादीनाम् इति पाठान्तरं, नाम पाठान्तरमपि अत्र दृश्यते इति भावः। एव एवं नूनं तर्हि प्रकृते किमुच्यते, नाम एवम् इत्यादिगणे पठितानां शब्दानाम् अन्तः अच् उदात्तः भवति, ततः शेषनिघातादिकं द्रष्टव्यं भवति। एवं खलु। अग्रे किं सह ते पुत्रसूरिभिः, अत्र सह इति शब्दः एवादिगणे पठ्यते, अस्य अन्तोदात्तता भवति, शेषनिघातः, सकारात् परतः अकारः अनुदात्तः तर्हि फलति। षष्ठस्य तृतीये सहस्य सः इति प्रकरणे सः शब्दः आद्युदात्तः इति प्राञ्चः, तच्चिन्त्यं, नाम तत् कथं तद्द्रष्टव्यम्। अन्तोदात्तः एवादिनाम् इत्यनेन तद् उच्यते। यद्यपि एवादिगणे के शब्दाः पठिताः, गणपाठः नाम एवादि नाम फिट् सूत्रानुसारं गणपाठः कः, अथवा शान्तनवाचार्येण एवादिगणे के शब्दाः अन्तर्भाविताः इति तु द्रष्टव्यम्। अस्तु, तच्चिन्त्यम् इत्युक्तवान् भवतु नाम। अग्रिमं सूत्रं पठामः। वावादीनामुभावुदात्तौ इत्यस्ति। वाव आदिः येषान्ते वावादयः तेषां वावादीनां षष्ठीविभक्तेः बहुवचनान्तमिदं भवति। उभौ इति प्रथमाविभक्तेः एकवचनान्तं भवति, उदात्तौ इत्यपि प्रथमाविभक्तेः एकवचनान्तं भवति। भिषोन्तोदात्तः इत्यतः भिषः इति अनुवर्तते। वाव इत्यादिः कश्चन गणः, वावादिः गणः, तस्मिन् गणे पठितानां शब्दानां तत्र अच् द्वयमपि उदात्तं भवति इति। सम्यक्। तत्र कथयति उभौ ग्रहणम् अनुदात्तं पदमेकवर्जमित्यस्य बाधाय। सम्यक्। तर्हि उदाहरणानि कानि? वाव इति एकमेव दत्तम्, अन्ये शब्दाः के तत्र भवन्ति इति तु द्रष्टव्यम्। अतः ते तु शब्दाः अन्वेष्टव्याः, यत्र उभौ अपि उदात्तौ भवतः वेदे द्रष्टव्यः। अतः अनुदात्तं पदमेकवर्जमिति न भवति, उभयोः अत्र उदात्तता भवति इति भावः। अग्रे चादयो अनुदात्ताः इति।
स्पष्टं नाम किमपि वक्तव्यमिति नास्ति। परन्तु चादीनामपि निपातत्वं भवति खलु। परन्तु विशेषेण सत्यं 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 नाम तत्र निपाताः आद्युदात्ताः इत्युक्तं खलु। अतः तत्रापि चादयः ये वर्तन्ते ते अनुदात्ताः भवन्ति। नाम चादिगणे पठितानि प्रातिपदिकानि अनुदात्तानि अनुदात्तस्वरयुक्तानि भवन्ति इति भावः। च वा ह अह इत्यादीनि किमपि तत्र वक्तव्यं नास्ति इति कृत्वा स्पष्टम् अर्थः अपि स्पष्टः एव अस्ति। अग्रे सूत्रं भवति यथेति पादान्ते। यथा इति अव्ययं भवति, इति अपि अव्ययं भवति। पादान्ते इति सप्तमी विभक्तेः एकवचनं भवति। पादस्य अन्तः पादान्तः, तस्मिन् पादान्ते फिषोन्तः उदात्तः इत्यतः फिषः इत्यनुवर्तते। चादयोनुदात्तः इत्यतः अनुदात्तः इति अनुवर्तते। सम्यक्। कोऽर्थः? यथा शब्दः इति पादस्य अन्ते यदि भवति तर्हि सर्वानुदात्ततां भजते इति भावः। कथयति यथा शब्दः पादान्ते अनुदात्तः स्यात् तन्नेमिभृभवो कथं तन्नेमिभृभवो यथा इति उदाह्रियते। तर्हि अत्र नाम वेदमन्त्रपादविशेषः अयम्। अत्र यथा इति अन्ते अस्ति, अतः अस्य सर्वानुदात्तत्वं भवति एवं खलु इत्यस्ति। ततः अत्र वो इति स्वरितः भवति इति कृत्वा परतः यथा इत्येतस्य एकश्रुतिः जायते। अतः तत्र अनुदात्तस्वरचिह्नाभावः दृश्यते। पादान्ते किं यथा नो अदितिः करत् इत्यस्ति। अतः प्रकृते तु पादान्ते नास्ति इति कृत्वा यथा इत्येतस्य सर्वानुदात्तता न भवति एवं खलु। आद्युदात्तता तु भवति। तेन निपातत्वं खलु अस्यापि। शेषनिघातादिकं भवति स्वरितविधानं च अत्र उदात्तादनुदात्तस्य स्वरितः इत्यादिकं तत्र यथा योग्यं द्रष्टव्यम्। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। प्रकारादि मूले पश्यामश्चेत् तत्र सूत्रं भवति प्रकारादिद्विरुक्तौ परस्यान्त उदात्तः। प्रकारादिद्विरुक्तौ परस्यान्त उदात्तः इत्यस्ति। प्रकारादिद्विरुक्तौ इति सप्तमी विभक्तेः एकवचनान्तं भवति। परस्य इति षष्ठी विभक्तेः एकवचनान्तं भवति। अन्तः इति प्रथमान्तं पदं भवति। उदात्तः इत्यपि प्रथमान्तं भवति। सम्यक्। फिषोन्तुदात्तः इत्यतः फिषः इत्यनुवर्तते। व्याख्याता किं कथयति? प्रकारे गुणवचनस्य इत्यादिद्वित्वे पदस्य अन्तोदात्तः स्यात् इति। एतच्च द्वित्वविधानम् अस्माभिः पूर्वं पठितमेव अस्ति। पटुपटुः अत्र पटुशब्दस्य प्रकारे गुणवचनस्य इत्यनेन द्वित्वं भवति। अतः प्रकारादिद्विरुक्तौ परस्यान्त उदात्तः इत्यनेन पटुशब्दस्य अन्ते सति पटुपटुः इति सिद्ध्यति। आम्, किमुक्तं तत्र परस्य अन्तः उदात्तः। तर्हि द्वितीयः यः पटुशब्दः अस्ति तस्य अन्तोदात्तता भवति। शेषनिघातः अनुदात्तं पदमेकवर्जम् इत्यनेन द्वितीयपशब्दस्य अकारः उदात्तः भवति इति भावः। अनुदात्तः भवति, क्षन्तव्यः एवं खलु इत्यस्ति अत्र विशेषः। समीचीनं। ततः फिट्सूत्रप्रकरणस्य अन्तिमं सूत्रम् अधुना पठामः। अन्तिमम् इदं सूत्रं भवति एवं। शेषं सर्वमनुदात्तं। सम्यक्। शेषम् इति प्रथमाविभक्तेः एकवचनान्तं, सर्वम् इति प्रथमान्तम्, अनुदात्तम् इत्यपि प्रथमान्तम्। गतसूत्रात् प्रकारादिद्विरुक्तौ परस्यान्त उदात्तः इत्यतः परस्य इति अनुवर्तते। फिषोन्त उदात्तः इत्यतः फिषः इति च अनुवर्तते। सम्यक्। कोऽर्थः? शेषं नित्यादिद्विरुक्तस्य परम् इत्यर्थः। तत्र गत उदाहरणे व्याख्याता न पठितः मया। एकक्षणं पठामः तदादौ। पटुपटुरिति ननु कर्मधारे वदुत्तरेषु इति कर्मधारे वदभावादेव समासस्य इति अन्तोदात्तत्वे सिद्धे व्यर्थमिदम् इति वाच्यम्।
तस्य पाणिनीयात् पूर्वप्रवृत्तत्वेन अदोषात् कस्य अस्य सूत्रस्य एवं खलु शेषं प्रकारादिद्वित्वाद् अन्यस्मिन् द्वित्वे परं सर्वम् अनुदात्तं स्यात् इति चतुर्थः पादः। अस्तु वयं प्रकृतसूत्रम् अनुसरामः। यत् सूत्रम् अस्माभिः आरब्धं वर्तते शेषं सर्वम् अनुदात्तम् इति। शेषं नित्यादिद्विरुक्तस्य परम् इत्यर्थः। नित्यादि नाम नित्यवीप्सयोः इत्यादिभिः सूत्रैः यद्वित्वं विहितं वर्तते तत्र परतः यद्विद्यमानं वर्तते तस्य सर्वात्मना अनुदात्तत्वं भवति इति भावः। प्रप्रायं दिवे दिवे इत्यस्ति एवं खलु नित्यवीप्सयोः इत्यनेन प्रकृते द्वित्वं विधीयते। प्रप्रायं दिवे दिवे प्रकृते दिवे दिवे इति द्वित्वम् अस्ति खलु तत्र अपरः दिवे इति यः शब्दः वर्तते तस्य सर्वानुदात्तत्वं भवति इति। परन्तु दिवे दिवे तत्र दिवे द्वितीयः दिवे इति यः वर्तते तस्मात् ऊर्ध्वं स्वरितस्वरः दृश्यते। आम् उदात्तादनुदात्तस्य स्वरितः प्रथमदिवे इत्येतस्य एकारः उदात्तः इति चिन्तयामि इति चतुर्थः पादः। मूले कथयति इति शान्तनवाचार्यप्रणीतेषु फिट्सूत्रेषु तुरीयः पादः। तुरीयः पादः अपि अत्र सम्पन्नतां गतः इति अस्ति अत्र विशेषः। समीचीनम्। एवञ्च फिट्सूत्राणि अपि इमानि सम्पन्नतां गतानि। फिट्सूत्रप्रकरणस्यास्य षष्ठः पाठः अयम् अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमं प्रकरणमादाय नाम स्वरप्रकरणे एव अवान्तरप्रकरणम् आदाय अग्रिमे पाठे उपस्थिताः भविष्यामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रारहन्ति चणैरुण्यैर्महर्षिभिरहरदिवन्तौ ष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। नमः सर्वेभ्यः श्रोतृभ्यः।